हवामहे निधीनां त्वा निधिपद्गं हवामहे वसो मम आहमजानि गर्भधामा त्वमजासि गर्भधम्मा अम्बे अम्बिके बालिके नमो नयति कश्चन सा स्वस्तस्वगः सुभद्रिकां काम्पे लवसनिं हरिः ॐ गणानां त्वा गणपतिं हवामहे प्रियाणां त्वा प्रियपतिं हवामहे निधीनां त्वा निधिपतिं हवामहे वसो मम आहमजानि गर्भधामा त्वमजासि गर्भधम्मा गायत्री त्रिष्टुप्जगत्यनुष्टुपङ्क्त्या सह बृहत्तुष्ण्या ककुसूचिभिः संयन्त त्वा द्विपदा जाश्च तुपदा स्त्रिपदा जाश्च खड्पदाः विच्छन्दाजाश्च सछन्दाः सूचिभिः संयन्त त्वा सहस्तोमाः सह छन्दसा वृताः सह प्रमारिखयः सप्तदेव्याः पूर्वे कम्पन्तामनुदसधीरा अन्नवालेभिरेरथ्यो नरस्मिन्ना जजाग्रतो दूरमुदै तिदैवन्तादुसुप्तस्य तथैवैति दूरङ्गमञ्ज्योतिखाञ्ज्योतिरेकान्तन्मे मनः शिवशङ्कल्पमस्तु येन कर्मण्यपसो मणिखिणो जिजे कृणवन्तविदधे क्वधीराः जतपूर्वं चक्षमन्ताः प्रजानां तन्मे मनः शिवशङ्कल्पमस्तु जित्प्रजानामुत चेतो धृतिसज ज्योतिरन्तरमृतं प्रजासु जिस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवशङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत्परिगृहीतममृतेन सर्वं येन जिजिस्तायते सप्ताहोता तन्मे मनः शिवशङ्कल्पमस्तु जेनेदं भूतं भुवन जिस्मिन्नरजः सामजजो गुङ्गे जिस्मिन् प्रतिष्ठिता रतना भाविवाराः जिस्मिन् चितं सर्वमोदं प्रजानां तन्मे मनः शिवशङ्कल्पमस्तु सुखारतिरस्वानेव जन्मनुख्यान्ने नीयते भीषुभिर्वाज्यिन इव रत्प्रतिष्ठां जदजिरञ्जविष्टां तन्मे मनः शिवशङ्कल्पमस्तु हरिः ॐ पुरुषः सहस्राक्षः सह सहस्रपात सभूमिग् सर्वतो सर्वात्यतिष्ठदशाङ्गुलं मा पुरुष एवेदग् सर्वं यद्भूतं यच्च भाव्यं मा उदामृतवशेषानो जधन्नेनातिरोहति एतावानस्य मयि मातोज्जायाश्च पुरुषः पादोस् विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदयितपुरुषः पादौ सिंह भवत् पुनः ततो विक्वं विक्रामत्सासनानसने अभि ततो विराड जायत विराजो अधिपुरो अत्यरिच्यत पश्चात् भूमिमतौ पुरः तस्माद्दिज्या सर्वहितं बृहदाज्यं